जय जिनेन। मेरा नाम है आरोही सुदीप मिश्री कोटकर, कारण जालौर, महाराष्ट्र। आज मैं आप सभी को तत्वार्थ सूत्र का चतुर्थ अध्याय सुनाने जा रही हूँ। क्षमार्गस्य नेतारं भीतारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये वन्दे तद्गुणलब्धये वन्दे तद्गुणलब्धये। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेशाः दशाष्टपञ्चद्वादशविकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामानिकत्रायस्त्रिंश परिषदात्मकरक्षलोकप्रकीर्णकाभियोग्यकिल्बिषैकशः त्रायस्त्रिंश लोकपालवर्जा व्यन्तर्ज्योतिष्काः पूर्वयो द्विन्द्राः कायाप्रविचारा ऐशानात् शेषाः स्पर्श रूप शब्द मनः प्रविचाराः परे प्रविचाराः भवनवासिनो सुरनाग विद्युत् सुपर्णाग्नि वातस्थनिदोदधि द्वीपदिक्कुमाराः व्यन्तरा किन्नर किंपुरुष महोरो गंधर्व यक्ष राक्षस भूत पिशाचाः ज्योतिष्काः सूर्या चन्द्रमसो ग्रह नक्षत्र प्रकीर्णकतारकाश्च मेरु प्रदक्षिणा नित्यगतयो नृलोके तत्कृतः कालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपरि उपरि सौधर्मैशान सानत कुमार माहेन्द्र ब्रह्मोत्तर लांतो कापिष्ट शुक्ल महाशुक्ल शतार सहस्रारेश्वानत प्राणतयो रारणाच्युतयो नवसुग्रैवेयकेषु विजय वैजयन्त जयन्ता पराजितेषु सर्वार्थ सिद्धोच्च। स्थिति प्रभाव सुखदतिलेशा विशुद्धेन्द्रियावधि विषयोधो दिखाः गति शरीर परिग्रहाभिमानतो हीनाः पीत पद्म शुक्ल लेशा द्वित्रिशेषेषु प्राग्रेवयकेभ्यः कल्पाः ब्रह्मलोकालया लौकान्तिकाः सारस्वतादित्यवह्निरुण्णगर्दतोयतुषिताव्याबाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिकमनुष्येभ्यः शेषास्त्रियज्ञोनयः स्थितिरसुरनागसुपर्णद्वीपशेषाणां सागरोपमत्रिपल्योपमार्धहीनमिताः सौधर्मनिशानयो सागरोपमे अधिके सानत्कुमारः माहेन्द्रयो सप्त त्रिसप्तनवैकोदश त्रयोदश पञ्चदशभिरधिकानि तु आरणाच्युत्यादुर्ध्वमैकैकेन नवसुग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धोच्च अपरापल्योपमधिकम् परतः परतः पूर्वा पूर्वानन्तरा नारकाणाञ्च द्वितीयादिषु दशवर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणाञ्च परापल्योपमधिकं ज्योतिष्काणाञ्च तदष्टभागोपरा लौकान्तिकानामष्टो सागरोपमानि सर्वेषाम् इति तत्त्वार्थसूत्रे चतुर्थ अध्यायः समाप्तम्।